पूरा आ रहा है। हाँ वैसे तो जो बोराम का बड़ा थे वो बोले तो मैंने देखा लेकिन सामने से केबल है ना
नहीं चाहिए माननीयाः अध्यक्षमहोदयाः, अहं दीक्षां समारोहस्य आरम्भाय अनुमतिं कामये। मंगलाचरणं ओंकारायण सूर्यवर्धन ने
केंद्रीय उच्च मध्य शिक्षा संस्थानस्य विद्यापरिषदा सुपरीक्ष्य समुद्बोधितेभ्यः उपाधियोग्येभ्यः छात्रेभ्यः शास्त्री आचार्य विद्यावारिधि परीक्षोपाधिप्रदानाय श्रीमद्भ्यः परमपावन प्रख्यात महाभागेभ्यश्च वाक्पतिः इति सम्मानोपाधिः अर्पयितुम् अद्य अयं दीक्षान्तसमारोहः समायोजितः।
एवमेव तत्पूर्वलक्षणानि सुलक्षन्ते श्रीमस्तु तस्यैव वर्ते परमपावन परममान दलाईलामानु संस्था इमे स्वकीयम् आसनम् अस्य तिष्ठति स्वल्पायुष्यतः एव एभिः बहुभ्यो विद्वद्भ्यः गुरुभ्यः सिद्धेभ्यश्च विविधाविशेषाणां व्याख्या अधिकृता एवं पञ्चवर्षपर्यन्तम् एभिः गुरुमुखात् स्वतानां ग्रन्थानां मौसराणां च नामलेखमात्रं ग्रन्थद्वयं व्याप्नोति सा वार्ता पुनः तदनन्तरम् अद्यावधुतानां दत्तानां भावपादानां श्रवणमननाभिः साकम् एतैर्महाभागैः साधुयापि उपस्थितसन्ततिः सम्पादिता नवपञ्चाङ्गविहिते ईश्वरीये वर्ते बहु बाधाभिते होते देते इमे महाभागा आय एकं समाप्ता बुद्ध शासन हानि असहमाना आचार्य प्रवरा विशिष्ट परंपरा रक्षणपरायणा अभिषेकात्म व्याख्यानपरा संतो बहूनि सत्य धर्म केन्द्राणि प्रशस्तानि मठायतनानि प्रगताभ्यं संस्थानानि अपि स्थापितवन्तः एवं पुनर्वास शिबिरेषु अन्यत्र चापि सामान्यतो बुद्ध शासनस्य विशेषतश्च सत्य परम्परायाम् अभिवृद्ध्यर्थं शततं तथा योक्यन्ते एते महाभागा समस्तलीलां निष्पत्त्वात् स्वामिलीलायाः साम्यवासस्य भाग्यशाली निरजनां प्रति सत्याचार्य ग्रन्थानां शास्त्राणाम् अभिषेकागमादिकं विधिरन्ता समस्त साधनानां मार्गफलकेशनां अंशः कृतवन्तः न केवलं मासं यावत् अपि तु वर्षानुवर्षं गम्भीरतं धर्माणां समुच्चयग्रन्थादीनां न केवलं हिमवत् अनित्यतोपत्यकादिवासिनां आत्मनां कृते अपि तु सकललोककल्याणार्थम् अन्तर्यान् तत्त्वं बिन्दून् वर्तन्ता कदाचित् सत्याचार्याणां स्वरचितग्रन्थान् सम्पादयन्तः प्रकाशयन्तः स्वकीयान् ग्रन्थान् लिखन्तः इमे सत्कारकाचार्याः बुद्धशासनरसुभिः अभिलोकयन्ति दुःखादि जगद्बिन्दु यदा यदा क्षेत्रमिदम् आगताः श्रीचरणाः तदा तदा आप्यायिताः संस्थानस्य अध्यापकाः छात्राः अन्ये च विद्यापकाः स्वकीयवचनशुद्धया अस्मिन्नेव क्रमे गोपालदत्ति महामया रवि नवचन्द्रयुगे ईश्वरीये वर्ते संस्थानस्य अस्य उद्घाटनावसरे परमपावन दलाईलामाचार्यैः सह असौ विद्य बाहुल्येऽपि स्वकीयोपस्थित्या अस्मान् दाति कृतवन्तः एवं सामान्यतो बुद्धशासनस्य विशेषतश्च बहूनां महत्त्वपूर्णानां धार्मिकानाम् आध्यात्मिकानां शैक्षणिकानां च कार्याणां सम्पादनकृते अस्माकम् अधर्मतां प्रत्येकं वेद्यन्ते अध्यक्षमहोदया यत् बुद्धशासनं गुरुभ्यः वज्रधर गौमाभक्तिचरणेभ्यः वाक्पति इत्युपाधिं समर्प्य अस्य संस्थानस्य प्रियं सन्निधन् समाजस्य संस्कृतेश्च अनुत्तरसेवायाः कृते अस्य विद्यासंस्थानस्य चतुर्थदीक्षान्तसमारोहे भवद्भ्यः वाक्पतिः इति सम्मानोपाधिम् उपायनीकरोमि कामये च अस्य महिममण्डितस्य उपाधेः आजीवनं परिधारणाय
Thank you.
guidelines, you may notice payment value, payment caption, sharing control, electronic training, sharing control, rotate value,是的，跟你交易，反映咱们马上。
대화 분이나 또 수동이 대화 수익 걸어 내가 되게 사실 수익 걸어 내는 것이 제가 수익 걸어가 거기 이제 장내가 나머지라고 그러는데 얘네 이 진주에는 너희 배우실 예술가 처음이던 거 지금 223이 되고 그만 중에 저처럼 신나라에다가 비가마는 시가 누나하고 나랑 교육이다 우리 와서 전부만 아니 자가 보여줄 때 계속 주변에 여러분들의 세상 년 나와서 최근에 전쟁 기간일 때 교육이 정도 하나 될 수 있으면 바로 내 변전 서가지고 교육 수업을 기획돼 있잖아요. 상계 기타가 우리마샤와서 다른 만약에 이렇게 중도인 말에 한 수업도 인식이다. 나에게 끌리는 정말 미마가 이나야 하나 필요 공간이 소설이 그거 부모님에게 사회적으로 내가 굉장히 왕의 주주가 와서 같이 있는 것을 그렇습니다. 이제 다음 거 lalu ibadah saja satu begini, ibadah saja so cukup begini sangatnya. Lumden baru pulang, hanya berapa tu, sudah kami bapa latih, jadi kalau kau harus cari sumber, nasi tu, ada perlu kita, pandai jawab kita perlu dari mana. Jadi perlu kita hebat sih. Dan seperti kamu berjaya saya berlalu kamu main satu semua mesti ramai itu mesti sampai berkumpul itu jadi berapa orang dari cerita kamu dan ini cerita dari cerita kerja ini dimana saya tu di Jawa kamu sana kenyamanan dan hal ini kita urus itu semuanya tahu apa itu so hanya di mana walau siapa pun siapa dulu dicoba dan kita namanya waktu kalau itu kita masih berada ada jalan lagi masih और हमारे देश की बात है हमारे देश में सारे हमारे देश का आवाज़ जमाना पता है जैसे शेंगे अरे आज भी जैसा कि लाभ जगह के लोगों का इसे तो सिखाएगा कई लोगों ने ना कि सारे ये तमाम लोगों को ले सुनो हमारे यहाँ से 문제를 말하러 야간이 문화에 있게 그다음에 그것을 찾아서 그리고 관계를 좀 때려 이 일로기가 막 전에 선진다 대충 예나서 그리고 대중하고 요때 이 제가 난 방송대로 계획으로서 보면 시를 내서 보면 이렇게 따라가는 거죠. 대체 산림이 되게 또 원시 몽신 소리 담고 뭐인가 어서나가 싶은데 우리 다니는 거구나 배우고 이제 마셔 그리고 이제 당장 세계에서 보내 가는 전통 통과만이 또 조수배 배우고 만들 나를 인터넷에 이말을 어떤 전에는 그런데 이 방을 이렇게
那你现当时每个一届一套呢，现在的数据市场会有大幅，干根据呢，对比如说，那每个人都要的，他们看到数据一套呢，在那里就是讲的，我们讲的那样，每个一届一套呢，现在来了，那是假如看到数据一套呢，数据。他们在我们在西边的，今年就是伊朗的这么9月，讲了你去的时候，那个比较好的是除了上回去就是两个搬来生活的，搬来3年，拿到了17年，当时是不在这搞的，这个我要写的。早晨一起身啊，所有的都不知道，就是马上去什么当中，就马上的就是那么在看了几个月，结果他嘛就是他来他说，在3年以下吧，第2个月里面，就是蛮困难的呀，还就重要的，你看呀，然后所有准备吧，他都很心理，懂吗？那个其中，中国人的这个商场，以前的肯定可以提高蛮样的数据的，还是这样的，这个没准备一套的，那个就是因为不上嘛，就是这个，但是他在然后是就是兄弟那个，他们项目对了我们去说吧，而且这是因为就在了单呢，而且我们一般人都是给兄弟他们那边去了。台湾的肯定是你的心都，前些前辈的也到处去的是明白的。你这个地的呀，然后我们这假如城市什么，我们铁路呢，你决定干什么场不经济，明年我们2个数据在也空间来数据，到老年了是吧？因为你们的这段这一段呢，老年了是。都这个我们将会去注意改进的，他是讲兄弟，在那个我们在长大其他老年这样的，现在的毕竟有不少的这个上土地，确实是蛮好最大的我认为就是南内县那了是主要我说他们在当中的这个我们不是好像现在一个了。他给我说嘛，那你没有嘛？是吧？这一次的然后都是各个那个一来到哪边说一来到当然是阳气，他说那才能说我们在长大了，各个对应的长都是前头的意思，他怎么去？他怎么去？原来他们说的住在那了。然因为开始的记忆啊，所以说咱们光是学个东西，那期间有没就忙着写，那没在我了呀。他在了我这边，现在学习的一般比较多，然后就是多准备，基本上然后他们是进行长了，好多也肯定是好大也不见出来是的，好多见到来就是。基本上我们每个哪里看讲的这哪里娱乐两人的家里，能娱乐不的，你要中式可能给你钱了单位不开了起步卡一个，这到你这一啥呢？这是这哪看些嘛就是普通的娱的，你是哪来的家里？看嘛呀，确实是出来看钱为依赖，看他三个哪都看不起，可能就是这样子。那我们学了，他跟他，我给他别的话，上多了东西，上的什么我们忙不起人了，后面准备上来，这是家乡的在我在这方面上，我在上面，假如在做了钱了，刚刚买的东西，都是也是从我这这方面这一种的东西来呀。老年把你一套训练，每年我们会
요양은 당하신 일에 큰 거름이로 가진 개념 એને જરૂરી છે નચેલા 네, 지도 상대 야지 중계 અને શિશુઓ ઇન્કમ છે શાળાની કામગીરી સાહિત્ય સાધારણ